ॐ श्री शिवध्यानं ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं महेशाम्नापरो देवो महिम्नो नापरास्तुतिः अघोराम्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परं कदा वाराणस्याममरतटिनीरोधसि वसन् वसानः कौपीनं शिरसि निदधाम्नोऽञ्जलिपुटम् अये गौरीनाथ त्रिपुरहर शम्भो त्रिनयनं प्रसीदेत्याक्रोशिन्निविशमिव नेष्यामि दिवसान्। श्रीगणेशाय नमः। श्रीपुष्पदन्त उवाच महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येषस्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोर्तदव्यावृत्त्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्पीता वाचः परममृतं निर्मितवतः स्तव ब्रह्मं किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदररक्षा प्रलयकृत् त्रयी व्यस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं याक्रोशिन् विददत इहैके जडधियः किमीहः किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्यैत्वयि यनवसरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगताः अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति अभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यात् दृजकुटिलनानापथजुषां मृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेति यत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं
ददति तु भवद्भ्रूप्रणिहिताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदम्। परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव। स्तुवञ्जिर्हेमि त्वां न खलु ननु दृष्टाः मुखरता। तवैश्वर्यं यत्नाद्यदुपरि विरिश्चिन्हरिरधः। परिच्छेतुं याताद् वनलमनलस्कन्धवपुषः। ततो भक्तिश्रद्धा भरगुरुगुणभ्यां गिरिशयत्। स्वयं तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम्। दशास्यो यद्बाहुम् अभृतर्णकण्डूपरवशन्। शिरः पद्मश्रेणिर्रचितचरणाम्भोरुहबलेः। स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम्। अमुष्यत्वत्सेवासमधिगतसारं भुजवनम्। बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयताः। अलभ्या पाताले प्यलसि चलितां गुष्ठशिरसि। प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः। यदृद्विं सूत्राम्णो वरद परमोच्चैरपि सतिम्। अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः। नतश्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोः। न कस्याप्युन्नत्यै भवति शिरसस्त्यै यवनतिः। अकाण्डः ब्रह्माण्डः क्षयचकितदेवासुरकृपा। विधेयस्यासीद्यं त्रिनयनविषं संवृतवतः। सकल्माषः कण्ठे तव न कुरुते न श्रियमहो। विकारोऽपि श्लाघ्यो भुवनभयभङ्गौ व्यसनिनाः। असिद्ध्वार्था नैव क्वचिदपि सदेवासुरनरे। निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः। सपश्यन्नीशत्वामितरसुरसाधारणमभूत्। स्मरस्मर्तव्यात्मा न हि वशिशुपथ्यः परिभवाः। महीपादाघातात् व्रजति सहसा संशयपदम्। पदं विष्णोर्ब्राह्म्यत् द्विजपरिगरुग्णग्रहगणम्। मुहुर्द्यौर्द्यौर्स्थैयात्यनिभृतजटाताडिततटा। जगद्रक्षायै त्वं नटसि ननु वामैव विभूता। वियद्व्यापी तारा गणगुणितफेनोद्गमरुचिः। प्रवाहो वाराम्यः पृषतलघुदृष्टः शिरसि ते। जगद्वीपाकारं जलधिवलयं तेन कृतमित्यनेनैवोज्ञैवं द्रुतमहिमदिव्यं तव वपुः। रथः क्षोणीयन्ता श्रतधृतिरगेन्द्रो धनुरथो। रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति। दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः। विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुदियः। हरिस्ते साहस्रं कमलबलिमाधाय पदयोः। यदेको नेतस्मिन् निजमुदहरं नेत्रकमलं। गतो भक्त्युद्रेकः
परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगताम् क्रतौ सूक्ते जाग्रत् त्वमसि फलयोगे क्रतुमताम् त्वकर्मः प्रध्वस्त्वं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवम् श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनाः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुमृताम् ऋषीणामार्द्विज्यं शरणदसदस्याः सुरगणाः क्रतुं भ्रश्यस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुश्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथं नाथ प्रसभमभिकं स्वादुहितरम् गतं रोहिद्भूतां रिरमयुषु मृष्यस्य वपुषा धनुष्पार्णे यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगौ व्याधरभसाः स्वलावण्यासं स्यात् द्रुतधनुषु मय्याय कृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्घघटनात् अवैतिस्त्वां बद्ध्वा बत वरदमुग्धा युवतयाः श्मशानेष्वा क्रीडा स्मरहरपिशाच्चाः सरचरा स्थिता भस्मालेपः स्नगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमवधायात्तमरुतः प्रहस्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं रुद इव निमज्जामृतमये दधन्त्यंस्तंस्तत्त्वं किमपि यमिनस्त्वत्किल भवान् त्वकर्मस्त्वं सोम त्वमसि पवनस्त्वं हुतवः त्वमाप्यस्त्वं व्योम त्वमुदरनिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न भिद्यंस्तंस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं त्रिस्तो वृत्तिर्स्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्दैर्वर्णैर्स्त्रिभिरभिदधत्तीर्णविकृति तुरीयन्ते धाम ध्वनिभिरवरुन्धानमुभिः समस्त्वं व्यस्त्वं त्वां शरणदगृह्णन्त्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोऽङ्ग्रः सह महान् तथा भीमेशाम्ना द्वितीयदभिधान्नाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्मे प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदयदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरशिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहरलजसे विश्वोत्पत्तौ भवाय नमो नमः
प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्त्वोद्रिक्तो मृणाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृषिपरिणतिचेतः क्लेशवश्वं क्वचेतं क्व च तव गुणसीमो लङ्घिनी शश्वदृद्धिः इति चकितममन्दी कृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरवरतरशाखा लेखनी पत्रमुर्वी लिखिते यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणाम्ना मीशपारं न याति। असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितुगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिमानो रुचिरमलघुभृत्यैः स्तोत्रमेतच्चकारम्। अहरहर नवद्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमां यः स भवति शिवलोके रुद्रतुल्यस्तथात्र्य। प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशां नापरो देवो महिम्नो नापरा स्तुतिः। अघोरां नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम्। दीक्षादानं तपस्तीर्थं ज्ञानं यागाधिकाः क्रियाः महिम्नस्तव पाठस्य कलानाहरति षोडशीम्। कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौलेर्देवदेवस्य दासः स गुरुनिजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकाङ्क्षित् दिव्यदिव्यं महिम्नः। सुरवरमुनिपूज्यं स्वर्गमोक्षेकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः। व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तः प्रणीतम्। आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम्। अनौपम्यं मनोहारी शिवमीश्वरवर्णमम्। इत्येषा वाङ्मयी पूजा श्रीमत्शङ्करपादयोः अर्पिता तेन देवेशः प्रियतां मे सदा शिवः। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर। यादृश्यासि महादेव तादृश्याय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवत भूतपतिर्महेशः। इति श्रीपुष्पदन्तविरचितं श्रीशिवमहिम्नः स्तोत्रं सम्पूर्णम्।